ఓం శ్రీ గురుభ్యో నమః. హరి ఓం గణనాహం త్వా గణపతిగుం భవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదః శృణ్వన్నోతిభిస్సిద్ధసాదనం ప్రణో దేవీ సరస్వతీ పాదేభిర్వాజినీపతి ధీనామభిత్రయవతు. గణేశాయ నమః. సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. భద్రం కర్ణేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్థిరైరంగైః స్తుష్టువాగుంసస్తనూభిः యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః స్వస్తి నో బృహస్పతిర్దధాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే. త్వమేవ ప్రత్యక్షం తత్వమసి. త్వమేవ కేవలం కర్తాసి. త్వమేవ కేవలం ధర్తాసి. త్వమేవ కేవలం హర్తాసి. త్వమేవ సర్వం ఖల్విదం బ్రహ్మాసి. త్వం సాక్షాదాత్మాసి నిత్యం. ఋతం వచ్మి సత్యం వచ్మి. అవత్వం మాం అవక్తారం అవశ్రోతారం అవధాతారం అవధాతారం అవానూచారం అవశిష్యం అవపశ్చాతాత్ అవపురస్తాత్ అవోత్తరాతాత్ అవదక్షిణాతాత్ అవచోర్ధ్వాతాత్ అవాధరాతాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयोऽभिज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते. सर्वं जगदिदं त्वत्तस्तिष्ठति. सर्वं जगदिदं त्वयि लयमेष्यति. सर्वं जगदिदं त्वयि प्रथयति. त्वं भूमिरापो नलो निलो नभः. त्वं चत्वारि वा आत्मदानि. त्वं गुणत्रयातीतः. त्वम् अवस्थात्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वं मूलाधारस्थितोऽसि नित्यं. त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु वरोम्. गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम्. एतत्तमनुस्वरूपम्. ककारः पूर्वरूपम्. अकारो मध्यमरूपम्. अनुस्वारश्चान्त्यरूपम्. बिन्दुरुत्तररूपम्. नाथसुन्धानम् सगुंहिता सन्धिः. सैषा गणेशविद्या गणगर्षिः निःसृद्गायत्री छन्दः गणपतिदेवता. ओं गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं पदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैर्भूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च षष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः कमलपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः. निधनपतये नमः. निधनपतान्तिकाय नमः. ऊर्ध्वाय नमः. ऊर्ध्वलिङ्गाय नमः. हिरण्याय नमः. हिरण्यलिङ्गाय नमः. स्वर्णाय नमः. स्वर्णलिङ्गाय नमः. दिव्याय नमः. दिव्यलिङ्गाय नमः. भवाय नमः. भवलिङ्गाय नमः. सर्वाय नमः. सर्वलिङ्गाय नमः. शिवाय नमः. शिवलिङ्गाय नमः. ज्वलाय नमः. ज्वललिङ्गाय नमः. आत्माय नमः. आत्मलिङ्गाय नमः. परमाय नमः. परमलिङ्गाय नमः.
एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवम् पुरुषस्य विद्मसहस्राज्यस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्रष्टाय धीमहि तन्नो नारसीकुम्भः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेवी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् साईरामाय विद्महे आत्मारामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतपरमान्नित्यं विश्वन्नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवते पदं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वन्नारायणः परः नारायणपरो ध्यानं नारायणपरः यस्त्वगञ्जगत्सर्वं दृश्यते श्रूयते विवा अन्तर्बहिस्तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविकं समुद्रयन्तं विश्वकम्भवम् अन्नमोषप्रदेकाशकं हृदयं शाप्रलोकम् अगोनिश्चाव्यवस्थाभ्यामुपरिदुष्टते द्वारमालाकुलं भाति पुष्पस्यायधनं महते सन्ततं प्रत्याघोषसन्निमहम् अस्यान्तसुरं घोषं तस्मिन् सर्वं दर्शितं तस्य मध्ये महानग्निर्विश्वार्थिर्विश्वतोमः स्याहीरस्वयस्तसन्ता सन्तावयदृष्टं देहमापादतुलमस्तका तस्य मध्ये मणिनिषायोर्द्वाव्यवस्थिता येनोयमध्यस्था विद्युल्लेखे निवासः निवासुखवत्वन्निवेधाभास्वतनोमा तस्याः शिखाया मध्ये ब्रह्मा आत्मा व्यवस्थितः तब्रह्म सशिवरसहरिशेन्द्रसोक्षरपरमश्वराट् सत्यं परं ब्रह्म कृष्णलिङ्गम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् जातवेदसे सुनभामसो ममराथि हतो निदहादिवेदः सरपरदुर्गानि विश्वानावे वसुन्दन्दरिदात्यग्ने तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले दुष्टाम्
दुर्गां देवीं शरणमहं प्रपद्ये सुतरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिरदुर्गान् विश्वा ओश्च पृथिवी बहुलान् उर्वी भवातोखायतनया यजयो विश्वाणिनो दुर्गः जातवेदः सिन्धुन्ननावादुरितादिभर्षिः अग्ने त्रिवन्मनसा गृणाणोऽस्माकं वाद्यविदातनूनाम् रतनायतगुं सहमानमुग्रमग्निगुं भवेम परमात्मस्थात् ततः परिषदु दुर्गारेश्वानामद्देवो दुरितात्यग्ने रत्नादिगमीत्योत्तरेषुनाथोतारुप्यतदसि स्वाञ्चाज्ञा सर्वं विप्रय स्वास्मभ्यं जुतो भगवायजस्व ओहर्जुष्णमहि जोषुक्तं तमेन्द्रविष्णोरसञ्चरेम आगस्य विष्णुमपि संवदानो वैष्णवें लोकयमादयन्ताम् कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् मेधा देवी दुषमाणा न आघात् दुष्पाधिभद्रासुमनस्य माना अया दुष्टानुसमाना दुरुक्तान् बृहत्पदेव विदते सुवीराः त्वया दुष्टरिषद्भवति देभित्वया ब्रह्मागतश्रेयरुदत्वया त्वया दुष्टश्चित्रं विन्दते वसुधानो दुषत्पत्रविणो न मेधे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना भुवावा दत्तां पुष्करस्रजा अप्सरासु जया मेधा गन्धर्वेषु जगन्मनः दैवी मेधा सरस्वती सामा मेधा सुरभिर्जुषतागुस्वा आवां मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्याम् ऊर्जस्वती पयसा विन्वमाना सामां मेधा सुप्रतीकाशुन्दाम् मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयेन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो राजो ददातु हंसाय विद्महे परमहंसाय धीमहि अन्नो हंस प्रचोदयात् न कर्मणा न प्रजया धनेरत्यागे नैके अमृतत्वमानशु परेण नाकं निहितं गुहायां विप्राजते तत्यतयो विशन्ति वेदान्तविज्ञाननिर्जितार्था संन्यासयोगाध्यलयशुद्धसत्त्वाः ते ब्रह्मलोके सुमरान्तकाले परामृतात् परिमुच्यन्ति सर्वे अहं विपापं परमेष्णभूतं यत्पुण्डरीकं पुरमत्यसघ्रस्तम् तत्राविदग्रं गगनं विशोगस्तस्मिन् यदन्तस्तदुपादिद्रव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरेधस्य परः स महेश्वरः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवोदोधैषवे नमः नमस्ते अस्तु तन्मने बाहुभ्यामुदते नमः यादृशुशिवतमाशिवं बभूवते धनुः शिवाजरव्यायातपदया नो रुद्रमणय यादे रुद्रशिवाधनूरघोरा पापकाशिनी तयास्तनभाषन्तमया गिरिशन्ताभिषाकशीः यामिशुङ्गिरिशन्तहस्ते विभर्जत्वभे शिवाङ्गिरिधृतामुरमाहिगुन्धे पुरुषं जगत् शिवेण वचसा त्वागिरिसाक्षामनामसि यथा नः सर्वमिज्जगदयक्ष्मणं सुमनासत् अद्य वोचदुभक्ता प्रथमो देव्योऽभिजये अयीकृत्य सर्वान् जम्पयन् सर्वाच्चयादु धान्या अदोव्यस्ताम्रो अणुरभ्रस्व मङ्गलः ये देवागुं रुद्रा अभितो दिक्षु श्रदा सहस्रतो वैशागुं मीडहीमहे अदोव्यो वदर्पधीरग्रीवो विलोहितः उदैनं गोपादुषन्नदुषन्नुदहार्यः उदैनं विश्वाभूतानि दुष्पौर्णयादिनः नमोऽस्मैरग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वारोहं तेभ्यो करन्नमः प्रपञ्चतन्महस्तभयोराग्नियोर्जाम् या सुरेहस्तैषभः परादा भगवो मम अवसत्यधनुस्वरं सहस्राक्षसते सुते
विद्यन्तनुर्गभर्तिनो विशल्यो बाणभागं पुत अनेसन्नस्येषवामनस्य निशङ्कते यादे धर्मीणष्टमहस्ते बभूव धेदनु तयास्मान् विश्वतस्मयस्मया वरिभुजा नमस्ते अस्ताय धायानाथाय दृष्टवे उमाभ्यामुदते नमो बाहुभ्यां तमदन्वये अस्मान् वृणक्तु विश्वतः अतो युस्तभारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिघाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च नमः शुभतगे च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वधाय च नमो हन्त्रे धनीये च नमो वृक्षेभ्यो हरिकेभ्यो नमः ताराय नमः सम्भवे च मयोभवे च नमः शङ्कराय च नमस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च कूल्याय च नमः भार्याय च भार्याय च नमः शरणाय च उत्तरणाय च नमः आधार्याय च नाट्याय च नमः शस्याय च वैन्याय च नमः सिकत्याय च प्रभाक्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् पञ्चमे मयश्च मे प्रियञ्च मे नुधामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे तयश्च मे वत्स्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे धर्ताच मे दैवश्च मे दुर्गश्च मे विष्मञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे मृदोश्च मे श्रीरञ्च मे लयश्च मरुदञ्च मे मृदञ्च मे लक्ष्मञ्च मे रामयश्च मे जीवादुश्च मे दीर्घायुध्वञ्च मे मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदञ्च मे ॐ योपां पुष्पं वेद पुष्पवान् व्रजवान् पशुमान् भवति चन्द्रभावां पुष्पम् पुष्पवान् व्रजवान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै रमन्नपामायतनम् आयतनवान् भवति यो वश्यतपदायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति
यश्चन्द्रभावापामायतनम् आयतनवान् भवति यश्चन्द्रमदायतनम् वेद आयतनवान् भवति आपो वै चन्द्रमदायतनम् आयतनवान् भवति य एवं वेद योपामायतनम् वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनम् वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनम् वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनम् वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनम् वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनम् वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसय्यसाहिने नमो वयम् वै श्रवणाय कुर्महे तवे कामान् कामकामाय वश्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः यदक्षरपदभ्रष्टम् मात्राहीनम् तयद्भवेत् तत्सर्वम् संयताम् देवनारायणि नमोऽस्तुते सर्गबन्धुमात्राणि पदभाराक्षराणि च घोराणि चातिरिक्तानि समस्तथा ईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशम् मयः रासोऽयमिति भावत्वादसहस्रा ईश्वरः अन्यदाचरणम् नास्ति भवे भजरणम् तस्मात् कारुण्यभावेन रक्ष रक्षता ईश्वरः हरिः ओम् दत्तश्वेता ईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः जय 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 गणपति देवा जय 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 गणपति देवा माता पार्वती पिता महादेवा जय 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 गणपति देवा पार्वती की समान
देवा। गुरु बाबा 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 नमो तुझे गुरु बाबा गुरु बाबा शांत स्वरूपा गुरु बाबा शांत स्वरूपा गुरु बाबा जय गुरुवर गुरुवर गुरु बाबा जय गुरुवर गुरुवर गुरु बाबा गुरु बाबा गुरु बाबा नमो तुझे गुरु बाबा विद्यानायक गुरु बाबा शांत स्वरूपा गुरु बाबा शांत स्वरूपा गुरु बाबा जय गुरुवर गुरुवर गुरु बाबा जय गुरुवर गुरुवर गुरु बाबा गुरु बाबा गुरु बाबा जगो जगो मां शंकरी मां जगो जगो मां शंकरी मां शंकरी मां भयंकरी मां जय जय जग जननी जगो मां शंकरी माता महेश्वरी पार्वती माता महेश्वरी पार्वती माता महेश्वरी पार्वती माता महेश्वरी पार्वती दया करो शिव रमना जगजननी मां जगो जगो मां शंकरी मां मंदिर में तुम राम हो साई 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 मस्जिद में नूरे मोहम्मद मस्जिद में नूरे मोहम्मद मस्जिद में अल्लाहु अकबर मस्जिद में अल्लाहु अकबर गुरुद्वारे
वाली माँ मेरी जोता वाली माँ भवानी
माता दी बोलो सारे जय माता दी बोलो माता दी बोलो सारे जय माता दी बोलो माता दी बोलो सारे जय माता दी बोलो मेरे रंग रंग जाओ साई माँ दुनिया महारानी तेरा वाली माता जगदिया जो वाली रंगवाली माता दुनिया पहाड़ा वाली तेरा वाली माता जगदिया जो वाली रंगवाली माता बोलो जय माता दी बोलो सारे जय माता दी बोलो जय माता दी बोलो सारे जय माता दी बोलो जय माता दी बोलो सारे जय माता दी बोलो जय माता दी बोलो सारे जय माता दी बोलो जय माता दी बोलो सारे जय माता दी बोलो माता रानी तेरी जय जयकार अम्बे रानी तेरी जय जयकार माता रानी तेरी जय जयकार अम्बे रानी तेरी जय जयकार माता रानी तेरी जय जयकार अम्बे रानी तेरी जय जयकार माता रानी तेरी जय जयकार अम्बे रानी तेरी जय जयकार माता रानी तेरी जय जयकार अम्बे रानी तेरी जय अम्बे रानी तेरी जय जयकार हे अखिलांडेश्वरी माँ अखिलांडेश्वरी माँ हे अखिलांडेश्वरी माँ अखिलांडेश्वरी माँ अनाथ रक्षकी माँ तरसगी माँ चामुंडेश्वरी करुणा
भक्त चढ़े दरबार मागे मारते रखते भक्त चढ़े दरबार भक्त चढ़े दरबार मागे मारते रखते भक्त चढ़े दरबार अब तो सुन लो अर्ज हमारी अब तो सुन लो अर्ज हमारी कर दो बेड़ा पार झलक दिखा दो तुझ पर बलि बन जाऊं तेरा वाली माँ जोता वाली माँ तारा वाली माँ लता वाली माँ तेरा वाली माँ जोता वाली माँ तारा वाली माँ लता वाली माँ भक्त चढ़े दरबार
समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।